तुलसी कल्याणी नमो विष्णुप्रिये शुभे नमो मोक्षप्रदे देवी नमः सम्पत्प्रदायिके तुलसी पातु माम् नित्यम् सर्वापद्भ्योऽपि सर्वदा कीर्तितापि स्मृता वापि पवित्रयति मानवम् नमामि शिरसा देवीम् तुलसीम् विलसत्तनुम् याम् दृष्ट्वा पापिनो मर्त्यामुच्यन्ते सर्वकिल्बिषात् तुलस्या रक्षितम् सर्वम् जगदेतच्चराचरम् या विनिहन्ति पापानि दृष्ट्वा वा पापिभिर्नरैः नमस्तुलस्यतितराम् यस्यै बद्धाञ्जलिम् कलौ कलयन्ति सुखम् सर्वम् स्त्रियो वैश्यास्तथा परे तुलस्या नापरम् किञ्चित्